ॐ श्रीगुरुभ्यो नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। त्यागमूर्तिं तपोनिष्ठं शारदार्चनतत्परं सच्चिदानन्दयोगीन्द्रं प्रत्यहं प्रणमाम्यहम्। ध्यानं सत्यज्ञानसुखस्वरूपममलं क्षीराब्धिमध्यस्थितं योगारूढमतिप्रसन्नवदनं भूषासहस्रोज्ज्वलं त्रयक्षं चक्रपिनाकसाभयवरान् बिभ्राणमर्कच्छविं छत्रीभूतपनीन्द्रमिन्दुधवलं लक्ष्मीनृसिंहं भजे। उपास्महे नृसिंहाख्यं ब्रह्मवेदान्तगोचरं भूयोल्लासितसंसार छेदहेतुं जगद्गुरुं प्रह्लादनुत गोविन्द वज्रस्तम्भज श्रीधर। अत्रैव तिष्ठ भगवन् रक्ष भक्तान् त्वदाश्रितान्। पराशर उवाच। मन्त्रज्ञानक्रियायोग सारभूतैश्च नामभिः ब्रह्मणा संस्तुतो विष्णुः सहस्रं तद्ब्रवीम्यहम्। ब्रह्मोवाच। श्रीनृसिंहसहस्रनामस्तोत्रम्। ॐ नमो नारसिंहाय वज्रदंष्ट्राय वज्रिणे वज्रदेहाय वज्राय नमो वज्रनखाय च। वासुदेवाय वन्द्याय वरदाय वरात्मने वरदाभयहस्ताय वराय वररूपिणे वरेण्याय वरिष्ठाय श्रीवराय नमो नमः। प्रह्लादवरदायैव प्रत्यक्षवरदाय च। परात्परपरेशाय पवित्राय पिनाकिने पावनाय प्रसन्नाय पाशिने पापहारिणे पुरुस्तुताय पुण्याय पुरुहूताय ते नमः। तत्पुरुषाय थत्याय पुराणपुरुषाय च। पुरोधसे पूर्वजाय पुष्कराक्षाय ते नमः। पुष्पहासाय हासाय महाहासाय शार्ङ्गिने सिंहाय सिंहराजाय जगद्वन्द्याय ते नमः। अट्टहासाय रोषाय ज्वालाहासाय ते नमः। भूतावासाय भासाय श्रीनिवासाय खड्गिने खड्गजिह्वाय सिंहाय खड्गवासाय ते नमः। नमो मूलाधिवासाय धर्मवासाय धन्विने धनञ्जयाय धन्याय नमो मृत्युञ्जयाय च। शुभञ्जयाय सूत्राय नमः शत्रुञ्जयाय च। निरञ्जनाय नीराय निर्गुणाय गुणाय च। निष्प्रपञ्चाय निर्वाणप्रदाय निबिडाय च। निरालम्बाय नीलाय निष्कलाय कलाय च। निमेषाय निबन्धाय निमेषगमनाय च। निर्द्वन्द्वाय निराशाय निश्चयाय निजाय च। निर्मलाय निदानाय निर्मोहाय निराकृते नमो नित्याय सत्याय सत्कर्मनिरताय च। सत्यध्वजाय मुञ्जाय मुञ्जिकेशाय केशिने हरिकेशाय केशाय गुडाकेशाय वै नमः। सुकेशायोर्ध्वकेशाय केशिसंहारकाय च। जलेशाय स्थलेशाय पद्मेशायोग्ररूपिणे। पुष्पेशाय कुलेशाय केशवाय नमो नमः। सूक्तिकर्णाय सूक्ताय रक्तजिह्वाय रागिणे। दीप्तरूपाय दीप्ताय प्रदीप्ताय प्रलोभिने। प्रच्छन्नाय प्रबोधाय प्रभवे विभवे नमः। प्रभञ्जनाय पान्थाय प्रमाय प्रतिमाय च। प्रकाशाय प्रतापाय प्रज्वलायोज्ज्वलाय च। ज्वालामालास्वरूपाय ज्वालाजिह्वाय ज्वालिने। महोज्ज्वलाय कालाय कालमूर्तिधराय च। कालान्तकाय कल्पाय कलनाय कलाय च। कालचक्राय चक्राय षट्चक्राय च चक्रिणे। अक्रूराय कृतान्ताय विक्रमाय क्रमाय च। कृतिने कृत्तिवासाय कृतज्ञाय कृतात्मने। सङ्क्रमाय च क्रुद्धाय क्रान्तलोकत्रयाय च। अरूपाय स्वरूपाय हरये परमात्मने। अजेयायादिदेवाय अक्षयाय क्षयाय च। अघोराय सुघोराय घोरघोरतराय च। नमोऽस्तु घोरवीर्याय लसद्घोराय ते नमः। घोराध्यक्षाय दक्षाय दक्षिणार्याय शम्भवे। अमोघाय गुणौघाय अनघायागहारिणे। मेघनादाय नाथाय तुभ्यं मेघात्मने नमः। मेघवाहनरूपाय मेघश्यामाय मालिने। व्यालयज्ञोपवीताय व्याघ्रदेहाय वै नमः। व्याघ्रपादाय ते व्याघ्रकर्मणे व्यापकाय च। विकटास्याय वीर्याय विष्टरश्रवसे नमः। विकीर्णनखदंष्ट्राय नखदंष्ट्रायुधाय च। विष्वक्सेनाय सेनाय विह्वलाय बलाय च। विरूपाक्षाय वीराय विशेषाक्षाय साक्षिणे। वीतशोकाय वित्ताय विस्तीर्णवदनाय च। विधानाय विधेयाय विजयाय जयाय च। विबुधाय विभावाय नमो विश्वम्भराय च। वीतरागाय विप्राय विटङ्कनयनाय च। विपुलाय विनीताय विश्वयोने नमो नमः। विडम्बनाय वित्ताय विश्रुताय वियोनये। विह्वलाय विवादाय नमो व्याहृतये नमः। विलासाय विकल्पाय महाकल्पाय ते नमः। बहुकल्पाय कल्पाय कल्पातीताय शिल्पिने। कल्पनाय स्वरूपाय फणितल्पाय वै नमः। तटित्प्रभाय तार्क्ष्याय तरुणाय तरस्विने। रसनायान्तरिक्षाय तापत्रयहराय च। तारकाय तमोघ्नाय तत्त्वाय च तपस्विने। तक्षकाय तनुत्राय वटवे तरलाय च। शतरूपाय शान्ताय शतधाराय ते नमः। शतपत्राय ताक्षाय स्थितये शान्तमूर्तये। शतक्रतुस्वरूपाय शाश्वताय शतात्मने। नमः सहस्रशिरसे सहस्रवदनाय च। सहस्राक्षाय देवाय दिशश्रोत्राय ते नमः। नमः सहस्रजिह्वाय महाजिह्वाय ते नमः। सहस्रनामधेयाय सहस्रजठराय च। सहस्रबाहवे तुभ्यं सहस्रचरणाय च। सहस्रार्कप्रकाशाय सहस्रायुधधारिणे। नमः स्थूलाय सूक्ष्माय सुसूक्ष्माय नमो नमः। सुक्षीणाय सुभिक्षाय सुराध्यक्षाय शौरिणे। धर्माध्यक्षाय धर्माय लोकाध्यक्षाय वै नमः। प्रजाध्यक्षाय शिक्षाय विपक्षक्षयमूर्तये। कालाध्यक्षाय तीक्ष्णाय मूलाध्यक्षाय ते नमः। अधोक्षजाय मित्राय सुमित्रवरुणाय च। शत्रुघ्नाय ह्यविघ्नाय विघ्नकोटिहराय च। रक्षोघ्नाय तमोघ्नाय भूतघ्नाय नमो नमः। भूतपालाय भूताय भूतावासाय भूतिने। भूतबेतालघाताय भूताधिपतये नमः। भूतग्रहविनाशाय भूतसंयमिने नमः। महाभूताय भृगवे सर्वभूतात्मने नमः। सर्वारिष्टविनाशाय सर्वसम्पत्कराय च। सर्वाधाराय सर्वाय सर्वार्तिहरये नमः। सर्वदुःखप्रशान्ताय सर्वसौभाग्यदायिने। सर्वज्ञायाप्यनन्ताय सर्वशक्तिधराय च। सर्वैश्वर्यप्रदात्रे च सर्वैश्वर्यविधायिने। सर्वज्वरविनाशाय सर्वरोगापहारिणे। सर्वाभिचारहन्त्रे च सर्वोत्पातविघादिने। पिङ्गाक्षायैकशृङ्गाय द्विशृङ्गाय मरीचये। बहुशृङ्गाय लिङ्गाय महाशृङ्गाय ते नमः। माङ्गल्याय मनोज्ञाय मन्तव्याय महात्मने। महादेवाय देवाय मातुलुङ्गधराय च। महामायाप्रसूताय मायिने जलशायिने। महोदराय मन्दाय मदनाय मदाय च। मधुकैटभहन्त्रे च माधवाय मुरारये। महावीर्याय धैर्याय चित्रवीर्याय ते नमः। चित्रकर्माय चित्राय नमस्ते चित्रभानवे। मायातीताय मायाय महावीर्याय ते नमः। महातेजाय बीजाय तेजोधाम्नि च बीजिने। तेजोमय नृसिंहाय तेजसां निधये नमः। महादंष्ट्राय तुष्टाय नमः पुष्टिकराय च। शिपिविष्टाय हृष्टाय पुष्टाय परमेष्ठिने। विशिष्टाय च शिष्टाय करिष्ठायेष्टदायिने। नमो ज्येष्ठाय श्रेष्ठाय तुष्टायामिततेजसे। अष्टाङ्गन्यस्तरूपाय सर्वदुष्टान्तकाय च। वैकुण्ठाय विकुण्ठाय केशिकण्ठाय कण्ठिने। कण्ठीरवाय लुण्ठाय निःशठाय हठाय च। सत्त्वोद्रिक्ताय कृष्णाय रजोद्रिक्ताय वेधसे। तमोद्रिक्ताय रुद्राय ऋक्यजुस्साममूर्तये। ऋतुध्वजाय कालाय मन्त्रराजाय मन्त्रिणे। त्रिनेत्राय त्रिवर्गाय त्रिधाम्ने च त्रिशूलिने। त्रिकालज्ञानरूपाय त्रिदेहाय त्रिधात्मने। नमस्त्रिमूर्तिवन्द्याय त्रितत्त्वज्ञानिने नमः। अक्षोभ्यायानिरुद्धाय अप्रमेयाय भानवे। अमृताय अनन्ताय अमितायामराय च। अपमृत्युविनाशाय अपस्मारविघातिने। अन्नदायान्नरूपाय अन्नायान्नभुजे नमः। आद्याय निरवद्याय वेद्यायाद्भुतकर्मणे। सत्योजाताय सन्ध्याय वैद्युताय नमो नमः। अध्वातीताय सत्त्वाय वागतीताय वाग्मिने। वागीश्वराय गोपाय गोप्त्रे गोहितकारिणे। गन्धर्वाय गभीराय गर्जितायोर्जिताय च। पर्जन्याय प्रबुद्धाय प्रधानपुरुषाय च। पद्माभाय सुनाभाय पद्मनाभाय भासिने। पद्मनेत्राय पद्माय पद्मायाः पतये नमः। पद्मोदराय पूताय पद्मकल्पोद्भवाय च। नमो हृत्पद्मवासाय भूपद्मोद्धरणाय च। शब्दब्रह्मस्वरूपाय ब्रह्मरूपधराय च। ब्रह्मणे ब्रह्मरूपाय ब्रह्मनेत्रे नमो नमः। ब्रह्मादये ब्राह्मणाय ब्रह्म ब्रह्मात्मने नमः। सुब्रह्मण्याय देवाय ब्रह्मण्याय त्रिवेदिने। परब्रह्मस्वरूपाय पञ्चब्रह्मात्मने नमः। नमस्ते ब्रह्मशिरसे तथाश्वशिरसे नमः। अथर्वशिरसे नित्यम् अशनिप्रमिताय च। नमस्ते तीक्ष्णदंष्ट्राय लोलाय ललिताय च। लावण्याय लवित्राय नमस्ते भासकाय च। लक्षणज्ञाय लक्ष्याय लक्षणाय नमो नमः। रसद्वीपाय दीप्ताय विष्णवे प्रभविष्णवे। वृष्णिमूलाय कृष्णाय श्रीमहाविष्णवे नमः। पश्यामि त्वां महासिंहं हारिणं वनमालिनं। क्रीटिनं कुण्डलिनं सर्वाङ्गं सर्वतोमुखम्। सर्वतः पाणिपादोरुं सर्वतोक्षि शिरोमुखं। सर्वेश्वरं सदा तुष्टं सत्त्वस्थं समरप्रियम्। बहुयोजनविस्तीर्णं बहुयोजनमायतं। बहुयोजनहस्ताङ्घ्रिं बहुयोजननासिकम्। महारूपं महावक्त्रं महादंष्ट्रं महाभुजं। महानादं महारौद्रं महाकायं महाबलम्। आनाभेर्ब्रह्मणो रूपम् आगलाद्वैष्णवं तथा। आशीर्षात् रौद्रमीशानं तदग्रे सर्वतः शिवम्। नमोऽस्तु नारायण नारसिंह। नमोऽस्तु नारायण वीरसिंह। नमोऽस्तु नारायण क्रूरसिंह। नमोऽस्तु नारायण दिव्यसिंह। नमोऽस्तु नारायण व्याघ्रसिंह। नमोऽस्तु नारायण पुच्छसिंह। नमोऽस्तु नारायण पूर्णसिंह। नमोऽस्तु नारायण रौद्रसिंह। नमो नमो भीषणभद्रसिंह। नमो नमो विह्वलनेत्रसिंह। नमो नमो ब्रह्मितभूतसिंह। नमो नमो निर्मलचित्तसिंह। नमो नमो निर्जितकालसिंह। नमो नमो कल्पितकल्पसिंह। नमो नमो कामदकामसिंह। नमो नमस्ते भुवनैकसिंह। द्यावापृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः। दृष्ट्वाद्भुतं रूपमुदग्रवेगं लोकत्रयं प्रव्यथितं महात्मन्। अमी हित्वा सुरसङ्घा विशन्ति केचिद्भीताः प्राञ्जलयो गृह्णन्ति। स्वस्तीत्युक्त्वा मुनयः सिद्धसङ्घाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः। रुद्रादित्या वसवो ये च साध्याः विश्वेश्विनौ मरुतश्चोष्मपाश्च। गन्धर्वयक्षासुरसिद्धसङ्घाः वीक्षन्ति त्वां विस्मिताश्चैव सर्वे। लेलिह्यसे ग्रसमानः समन्तात् लोकान् समग्रान् वदनैर्ज्वलद्भिः। तेजोभिरापूर्य जगत्समग्रं भासस्तवोग्राः प्रतपन्ति विष्णो। भविष्णुस्त्वं सहिष्णुस्त्वं भ्राजिष्णुर्जिष्णुरेव च पृथ्वी त्वमन्तरिक्षं च पर्वतारण्यमेव च। कलाकाष्ठाविलिप्तस्त्वं मुहूर्तप्रहरादिकम् अहोरात्रं त्रिसन्ध्या च पक्षमासर्तुवत्सराः। युगादिर्युगभेदस्त्वं संयोगो युगसन्धयः नित्यं नैमित्तिकं काम्यं महाप्रलयमेव च। करणं कारणं कर्ता भर्ता हर्ता त्वमीश्वरः सत्कर्ता सत्कृतिर्गोप्ता सच्चिदानन्दविग्रहः। प्राणस्त्वं प्राणिनां प्रत्यगात्मा त्वं सर्वदेहिनां सुज्योतिस्त्वं परञ्ज्योतिः आत्मज्योतिः सनातनः। ज्योतिर्लोकस्वरूपस्त्वं ज्योतिर्ज्ञो ज्योतिषां पतिः स्वाहाकारस्वधाकारो वषट्कारः कृपाकरः। हन्ताकारो निराकारो वेदाकारश्च शङ्करः अकारादिक्षकारान्तः ओङ्कारो लोककारकः। एकात्मा त्वमनेकात्मा चतुरात्मा चतुर्भुजः चतुर्मूर्तिश्चतुर्दंष्ट्रश्चतुर्वेदमयोत्तमः। लोकप्रियो लोकगुरुः लोकेशो लोकनायकः लोकसाक्षी लोकपतिः लोकात्मा लोकलोचनः। लोकाधारो बृहल्लोको लोकालोकमयो विभुः लोककर्ता महाकर्ता कृतकर्ता कृतागमः। अनादिस्त्वम् अनन्तस्त्वं भूतो भूतविग्रहः स्तुतिस्तुत्यस्तव प्रीतस्तोता नेता नियामकः। त्वं गतिस्त्वं मतिर्मह्यं पिता माता गुरुः सखा सुहृदश्चात्मरूपस्त्वं त्वां विना नास्ति मे गतिः। नमस्ते मन्त्ररूपाय अस्त्ररूपाय ते नमः बहुरूपाय रूपाय पञ्चरूपधराय च। भद्ररूपाय रूढाय योगरूपाय योगिने समरूपाय योगाय योगपीठस्थिताय च। योगगम्याय सौम्याय ध्यानगम्याय ध्यायिने ध्येयगम्याय धाम्ने च धामाधिपतये नमः। धराधराय धर्माय धारणाभिरताय च नमो धात्रे च सन्धात्रे विधात्रे च धराय च। दामोदराय दान्ताय दानवान्तकराय च नमः संसारवैद्याय भेषजाय नमो नमः। शिरध्वजाय शान्ताय वातायाप्रमिताय च सारस्वताय संसारनाशनायाक्षमालिने। असिचर्मधरायैव षट्कर्मनिरताय च विकर्माय सुकर्माय परकर्मविघातिने। सुकर्मणे मन्मथाय नमो मर्माय मर्मिणे करिचर्मवसानाय करालवदनाय च। कवये पद्मगर्भाय भूगर्भाय कृपानिधे ब्रह्मगर्भाय गर्भाय बृहद्गर्भाय धूर्जटे। नमस्ते विश्वगर्भाय श्रीगर्भाय जितारये नमो हिरण्यगर्भाय हिरण्यकवचाय च। हिरण्यवर्णदेहाय हिरण्याक्षविनाशिने हिरण्यकनिहन्त्रे च हिरण्यनयनाय च। हिरण्यरेतसे तुभ्यं हिरण्यवदनाय च नमो हिरण्यशृङ्गाय निःशृङ्गाय च शृङ्गिने। भैरवाय सुकेशाय भीषणायान्त्रमालिने चण्डाय तुण्डमालाय नमो दण्डधराय च। अखण्डतत्त्वरूपाय कमण्डलुधराय च नमस्ते दण्डसिंहाय सत्यसिंहाय ते नमः। नमस्ते श्वेतसिंहाय पीतसिंहाय ते नमः। नीलसिंहाय नीलाय रक्तसिंहाय ते नमः। नमो हरिद्रसिंहाय धूम्रसिंहाय ते नमः। मूलसिंहाय मूलाय बृहत्सिंहाय ते नमः। पातालस्थितसिंहाय नमः पर्वतवासिने नमो जलस्थसिंहाय अन्तरिक्षस्थिताय च। कालाग्निरुद्रसिंहाय चण्डसिंहाय ते नमः। अनन्तजिह्वसिंहाय अनन्तगतये नमः। नमो विचित्रसिंहाय बहुसिंहस्वरूपिणे अभयङ्करसिंहाय नारसिंहाय ते नमः। नमोऽस्तु सिंहराजाय नरसिंहाय ते नमः। सप्ताब्धिमेखलायैव सप्तसामस्वरूपिणे सप्तलोकान्तरस्थाय सप्तस्वरमयाय च सप्तार्चिरूपदंष्ट्राय सप्ताश्वरथरूपिणे सप्तवायुस्वरूपाय सप्तछन्दोमयाय च स्वच्छाय स्वच्छरूपाय स्वच्छन्दाय च ते नमः। श्रीवत्साय सुवेशाय श्रुतये श्रुतमूर्तये शुचिश्रवाय शूराय सुप्रभाय सुधन्विने शुभ्राय सुरनाथाय सुलभाय शुभाय च सुदर्शनाय सूक्ष्माय निरुक्ताय नमो नमः। सुप्रभावस्वभावाय भवाय विभवाय च सुशाखाय विशाखाय सुमुखाय सुखाय च सुनखाय सुदंष्ट्राय सुरदाय सुधाय च सांख्याय सुरमुख्याय प्रख्याताय प्रभाय च। नमः कट्वाङ्गहस्ताय केटमुद्गरपाणये खगेन्द्राय मृगेन्द्राय नगेन्द्राय ध्रुवाय च। नागकेयूरहाराय नागेन्द्रायाघमर्दिने नदीवासाय नागाय नानारूपधराय च। नागेश्वराय नागाय नमिताय नराय च नागान्तकरतायैव नरनारायणाय च। नमो मत्यस्वरूपाय कच्छपाय नमो नमः। नमो यज्ञवराहाय नृसिंहाय नमो नमः। विक्रमाक्रान्तलोकाय वामनाय महौजसे नमो भार्गवरामाय रावणान्तकराय च। नमस्ते बलरामाय कंसप्रध्वंसकारिणे बुद्धाय बुद्धरूपाय तीक्ष्णरूपाय कल्किने। आत्रेयायाग्निनेत्राय कपिलाय द्विजाय च क्षेत्राय पशुपालाय पशुवक्त्राय ते नमः। गृहस्थाय वनस्थाय यतये ब्रह्मचारिणे स्वर्गापवर्गदात्रे च तद्भोक्त्रे च मुमुक्षवे। सालग्रामनिवासाय क्षीराब्धिशयनाय च श्रीशैलाद्रिनिवासाय शिलावासाय ते नमः। योगिहृत्पद्मवासाय महाहंसाय ते नमः। गुहावासाय गुह्याय गुप्ताय गुरवे नमः। नमो मूलाधिवासाय नीलवस्त्रधराय च पीतवस्त्रधरायैव रक्तवस्त्रधराय च। रक्तमालाविभूषाय रक्तगन्धानुलेपिने धुरन्धराय धूर्ताय दुर्गमाय धुराय च। दुर्मदाय दुरन्ताय दुर्धराय नमो नमः। दुर्निरीक्ष्याय दीप्ताय दुर्दशाय द्रुमाय च। दुर्भेदाय दुराशाय दुर्लभाय नमो नमः। दृप्ताय दीप्तवक्त्राय दुर्दृप्तनयनाय च। उन्मत्ताय प्रमत्ताय नमो दैत्यारये नमः। रसज्ञाय रसेशाय आकर्णनयनाय च। पथ्याय परितोषाय रथ्याय रसिकाय च। ऊर्ध्वकेशोर्ध्वरूपाय नमस्ते शोर्ध्वरेतसे। ऊर्ध्वसिंहाय सिंहाय नमस्ते चोर्ध्वबाहवे। परप्रध्वंसकायैव शङ्खचक्रधराय च। गदापद्मधरायैव पञ्चबाणधराय च। कामेश्वराय कामाय कामरूपाय कामिने। नमः कामविहाराय कामरूपधराय च। सोमसूर्याग्निनेत्राय सोमपाय नमो नमः। नमः सोमाय वामाय वामदेवाय ते नमः। सामस्वराय सौम्याय भक्तिगम्याय ते नमः। कूष्माण्डगणनाथाय सर्वश्रेयस्कराय च। भीष्माय भीकरायैव भीमविक्रमणाय च। मृगग्रीवाय जीवाय जिताय जितकाशिने। जटिने जामदग्न्याय नमस्ते जातवेदसे। जपाकुसुमवर्णाय जप्याय जपिताय च। जरायुजायाण्डजाय स्वेदजायोद्भिजाय च। जनार्दनाय रामाय जानवीजनकाय च। जराजन्मविदूराय प्रद्युम्नाय प्रबोधिने। रौद्रजिह्वाय रुद्राय वीरभद्राय ते नमः। चिद्रूपाय समुद्राय कद्रुद्राय प्रचेतसे। इन्द्रियायेन्द्रियज्ञाय नमोऽस्त्विन्द्रानुजाय च। अतीन्द्रियाय सान्द्राय इन्दिरापतये नमः। ईशानाय च ईड्याय ईप्सिताय इनाय च। व्योमात्मने च व्योम्ने च नमस्ते व्योमकेशिने। व्योमाधाराय च व्योमवक्त्रायासुरघातिने नमस्ते व्योमदंष्ट्राय व्योमवासाय ते नमः। सुकुमाराय रामाय शिंशुमाराय ते नमः। विश्वाय विश्वरूपाय नमो विश्वात्मकाय च। ज्ञानात्मकाय ज्ञानाय विश्वेशाय परात्मने। एकात्मने नमस्तुभ्यं नमस्ते द्वादशात्मने। चतुर्विंशतिरूपाय पञ्चविंशतिमूर्तये। षड्विंशकात्मने नित्यं सप्तविंशतिकात्मने। धर्मार्थकाममोक्षाय विमुक्ताय नमो नमः। भावशुद्धाय सिद्धाय साध्याय शरभाय च। प्रबोधाय सुबोधाय नमो बुद्धिप्रदाय च। स्निग्धाय च विदग्धाय। मुग्धाय मुनये नमः। प्रियश्रवाय श्राव्याय सुश्रवाय श्रवाय च ग्रहेशाय महेशाय ब्रह्मेशाय नमो नमः। श्रीधराय सुतीर्थाय हयग्रीवाय ते नमः। उग्राय चोग्रवेगाय उग्रकर्मरताय च। उग्रनेत्राय व्यग्राय समग्रगुणशालिने बालग्रहविनाशाय पिशाचग्रहघातिने। दुष्टग्रहनिहन्त्रे च निग्रहानुग्रहाय च वृषध्वजाय वृष्ण्याय वृषाय वृषभाय च। उग्रश्रवाय शान्ताय नमः श्रुतिधराय च। नमस्ते देवदेवेश नमस्ते मधुसूदन। नमस्ते पुण्डरीकाक्ष नमस्ते दुरितक्षय नमस्ते करुणासिन्धो नमस्ते समितिञ्जय। नमस्ते नारसिंहाय नमस्ते गरुडध्वज यज्ञध्वज नमस्तेऽस्तु कालध्वज जयध्वज। अग्निनेत्र नमस्तेऽस्तु नमस्ते ह्यमरप्रिय महानेत्र नमस्तेऽस्तु नमस्ते भक्तवत्सल। धर्मनेत्र नमस्तेऽस्तु नमस्ते करुणाकर पुण्यनेत्र नमस्तेऽस्तु नमस्ते भीष्टदायक। नमो नमस्ते जयसिंहरूप नमो नमस्ते वरसिंहरूप नमो नमस्ते गुरुसिंहरूप नमो नमस्ते नरसिंहरूप। मङ्गलं स्तम्भडिम्भाय मङ्गलं मृत्युमृत्यवे मङ्गलं रौद्ररूपाय नरसिंहाय मङ्गलम्। ॐ श्री लक्ष्मी नृसिंह परब्रह्मणे नमः। ॐ श्रीं श्रियै नमः। ॐ बूं भूम्यै नमः। ॐ नीं नीलायै नमः।